सहस्रशो वैखामेल ईमहे असो यो वसर्पतेरीलो दिलोहिता उतैन गोपादृशन्दृशन्दहारयः सदृष्टो हृदयान्तिनः नमस्तु नीलग्रीवाय सहस्राक्षाय मेलुके अथो ये अश्युत सत्मानो हं तेभ्यो करं नमः तमं च धन्वनः ॐ त्वं उभयोरारतोरजं याश्च ते हस्तैभवः पराता भगवो भवः निजम् धनो कपटिनो विसर्गबाणवानुतः अनेशन्नश्यया इभवः आहुरस्य निखण्डेः राते हेतिरमिडुष्कमं तं हस्ते बभुवते धनुः तया अस्मान् विश्वतः त्वम् अयच्छमया परिभुजः परिते धन्वनो हेतिर अस्मान् विरक्तो विश्वतः अथो ये विपुलीकवारे अस्मान् विधेहितम् अवतत्य धनुष्कमं सहस्राक्षा सते हृदे सिर्या सल्यानां मुखा शिवो नाहं सुमना भव नमस्त आयुधाय अनाथकाय विष्णवे युवाभ्यां कृतते नमो बाहुभ्यां तव धन्वरे मानो महान्तमं कृतमानोचितमं मानो मदीः पीतरं मोदमातरं मुखानां क्रियास्तन्भो रुदणिः मानस्तते परमये मानमाय मानगोपमानमस्ते भूरिरेव मानो विरान्तभानो वदीरहविस्मतः सदमि कृत्वा हवामहे ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवराय च ॐ नमः शिवातत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् प्रजामहे सुगन्धिं पुष्टिवदनं महामरुदारुदनुरमङ्गलनाभूयमाङ्गुदात्तः ॐ श्रीशान्तसदाशिवाय नमः ॐ श्रीकालाय वृन्दाय नमो नमः श्रीकालाय वृन्दाय नमो नमः सुकृतम् ॐ तत्पुरुषाय